उग्रं वीरं महाविष्णुं ज्वलन्तं सर्वदोमुखं नृसिंहं भीषणं भद्रं मृत्योर्मृत्युनमाम्यहम् ॐ उग्रं वीरं महाविष्णुं ज्वलन्तं सर्वदोमुखं नृसिंहं भीषणं भद्रं मृत्योर्मृत्युनमाम्यहम् उग्रं वीरं महाविष्णुं ज्वलन्तं सर्वदोमुखं नृसिंहं भीषणं भद्रं मृत्योर्मृत्युनमाम्यहम् ॐ उग्रं वीरं महाविष्णुं ज्वलन्तं सर्वदोमुखं नृसिंहं भीषणं भद्रं मृत्योर्मृत्युनमाम्यहम् उग्रं वीरं महाविष्णुं ज्वलन्तं सर्वदोमुखं नृसिंहं भीषणं भद्रं मृत्योर्मृत्युनमाम्यहम् ॐ उग्रं वीरं महाविष्णुं ज्वलन्तं सर्वदोमुखं नृसिंहं भीषणं भद्रं मृत्योर्मृत्युनमाम्यहम् ॐ उग्रं वीरं महाविष्णुं ज्वलन्तं सर्वदोमुखं नृसिंहं भीषणं भद्रं मृत्योर्मृत्युनमाम्यहम् ॐ उग्रं वीरं महाविष्णुं ज्वलन्तं सर्वदोमुखं नृसिंहं भीषणं भद्रं मृत्योर्मृत्युनमाम्यहम् ग्रं वीरं महाविष्णुं ज्वलन्तं सर्वदोमुखं नृसिंहं भीषणं भद्रं मृत्योर्मृत्युनमाम्यहम् ॐ उग्रं वीरं महाविष्णुं ज्वलन्तं सर्वदोमुखं नृसिंहं भीषणं भद्रं मृत्योर्मृत्युनमाम्यहम् ॐ उग्रं वीरं महाविष्णुं ज्वलन्तं सर्वदोमुखं नृसिंहं भीषणं भद्रं मृत्योर्मृत्युनमाम्यहम् ॐ उग्रं वीरं महाविष्णुं ज्वलन्तं सर्वदोमुखं नृसिंहं भीषणं भद्रं मृत्योर्मृत्युनमाम्यहम् उग्रं वीरं महाविष्णुं ज्वलन्तं सर्वदोमुखं नृसिंहं भीषणं भद्रं नमाम्यहम् ॐ उग्रं वीरं महाविष्णुं ज्वलन्तं सर्वदोमुखं नृसिंहं भीषणं भद्रं नमाम्यहम् ॐ उग्रं वीरं महाविष्णुं ज्वलन्तं सर्वदोमुखं नृसिंहं भीषणं भद्रं मृत्योर्मृत्युनमाम्यहम् ॐ उग्रं वीरं महाविष्णुं ज्वलन्तं सर्वदोमुखं नृसिंहं भीषणं भद्रं मृत्योर्मृत्युनमाम्यहम् उग्रं वीरं महाविष्णुं ज्वलन्तं सर्वदोमुखं नृसिंहं भीषणं भद्रं मृत्योर्मृत्युनमाम्यहम् ॐ उग्रं वीरं महाविष्णुं ज्वलन्तं सर्वदोमुखं नृसिंहं भीषणं भद्रं मृत्योर्मृत्युनमाम्यहम् उग्रं वीरं महाविष्णुं ज्वलन्तं सर्वदोमुखं नृसिंहं भीषणं भद्रं मृत्योर्मृत्युनमाम्यहम् ॐ उग्रं वीरं महाविष्णुं ज्वलन्तं सर्वदोमुखं नृसिंहं भीषणं भद्रं मृत्योर्मृत्युनमाम्यहम् उग्रं वीरं महाविष्णुं ज्वलन्तं सर्वदोमुखं नृसिंहं भीषणं भद्रं मृत्योर्मृत्युनमाम्यहम् ॐ उग्रं वीरं महाविष्णुं ज्वलन्तं सर्वदोमुखं नृसिंहं भीषणं भद्रं मृत्योर्मृत्युनमाम्यहम् उग्रं वीरं महाविष्णुं ज्वलन्तं सर्वदोमुखं नृसिंहं भीषणं भद्रं मृत्योर्मृत्युनमाम्यहम् ॐ उग्रं वीरं महाविष्णुं ज्वलन्तं सर्वदोमुखं नृसिंहं भीषणं भद्रं ॐ उग्रं वीरं महाविष्णुं ज्वलन्तं सर्वदोमुखं नृसिंहं भीषणं भद्रं मृत्योर्मृत्युनमाम्यहम् ॐ उग्रं वीरं महाविष्णुं ज्वलन्तं सर्वदोमुखं नृसिंहं भीषणं भद्रं ॐ उग्रं वीरं महाविष्णुं ज्वलन्तं सर्वदोमुखं नृसिंहं भीषणं भद्रं मृत्योर्मृत्युनमाम्यहम् ॐ उग्रं वीरं महाविष्णुं ज्वलन्तं सर्वदोमुखं नृसिंहं भीषणं भद्रं मृत्योर्मृत्युनमाम्यहम् ग्रं वीरं महाविष्णुं ज्वलन्तं सर्वदोमुखं नृसिंहं भीषणं भद्रं मृत्योर्मृत्युनमाम्यहम् ॐ उग्रं वीरं महाविष्णुं ज्वलन्तं सर्वदोमुखं नृसिंहं भीषणं भद्रं मृत्योर्मृत्युनमाम्यहम् उग्रं वीरं महाविष्णुं ज्वलन्तं सर्वदोमुखं नृसिंहं भीषणं भद्रं मृत्योर्मृत्युनमाम्यहम् ॐ उग्रं वीरं महाविष्णुं ज्वलन्तं सर्वदोमुखं नृसिंहं भीषणं भद्रं मृत्योर्मृत्युनमाम्यहम् अग्रं वीरं महाविष्णुं ज्वलन्तं सर्वदोमुखं नृसिंहं भीषणं भद्रं मृत्योर्मृत्युनमाम्यहम् ॐ उग्रं वीरं महाविष्णुं ज्वलन्तं सर्वदोमुखं नृसिंहं भीषणं भद्रं मृत्योर्मृत्युनमाम्यहम् अग्रं वीरं महाविष्णुं ज्वलन्तं सर्वदोमुखं नृसिंहं भीषणं भद्रं मृत्योर्मृत्युनमाम्यहम् ॐ उग्रं वीरं महाविष्णुं ज्वलन्तं सर्वदोमुखं नृसिंहं भीषणं भद्रं मृत्योर्मृत्युनमाम्यहम् उग्रं वीरं महाविष्णुं ज्वलन्तं सर्वदोमुखं नृसिंहं भीषणं भद्रं मृत्योर्मृत्युनमाम्यहम् ॐ उग्रं वीरं महाविष्णुं ज्वलन्तं सर्वदोमुखं नृसिंहं भीषणं भद्रं मृत्योर्मृत्युनमाम्यहम् ग्रं वीरं महाविष्णुं ज्वलन्तं सर्वदोमुखं नृसिंहं भीषणं भद्रं मृत्योर्मृत्युनमाम्यहम् ॐ उग्रं वीरं महाविष्णुं ज्वलन्तं सर्वदोमुखं नृसिंहं भीषणं भद्रं मृत्योर्मृत्युनमाम्यहम् उग्रं वीरं महाविष्णुं ज्वलन्तं सर्वदोमुखं नृसिंहं भीषणं भद्रं नमाम्यहम् ॐ उग्रं वीरं महाविष्णुं ज्वलन्तं सर्वदोमुखं नृसिंहं भीषणं भद्रं नमाम्यहम् ॐ उग्रं वीरं महाविष्णुं ज्वलन्तं सर्वदोमुखं नृसिंहं भीषणं भद्रं मृत्योर्मृत्युनमाम्यहम् ॐ उग्रं वीरं महाविष्णुं ज्वलन्तं सर्वदोमुखं नृसिंहं भीषणं भद्रं मृत्योर्मृत्युनमाम्यहम् उग्रं वीरं महाविष्णुं ज्वलन्तं सर्वदोमुखं नृसिंहं भीषणं भद्रं मृत्योर्मृत्युनमाम्यहम् ॐ उग्रं वीरं महाविष्णुं ज्वलन्तं सर्वदोमुखं नृसिंहं भीषणं भद्रं मृत्योर्मृत्युनमाम्यहम् उग्रं वीरं महाविष्णुं ज्वलन्तं सर्वदोमुखं नृसिंहं भीषणं भद्रं मृत्योर्मृत्युनमाम्यहम् ॐ उग्रं वीरं महाविष्णुं ज्वलन्तं सर्वदोमुखं नृसिंहं भीषणं भद्रं मृत्योर्मृत्युनमाम्यहम् उग्रं वीरं महाविष्णुं ज्वलन्तं सर्वदोमुखं नृसिंहं भीषणं भद्रं मृत्योर्मृत्युनमाम्यहम् ॐ उग्रं वीरं महाविष्णुं ज्वलन्तं सर्वदोमुखं नृसिंहं भीषणं भद्रं मृत्योर्मृत्युनमाम्यहम् उग्रं वीरं महाविष्णुं ज्वलन्तं सर्वदोमुखं नृसिंहं भीषणं भद्रं मृत्योर्मृत्युनमाम्यहम् ॐ उग्रं वीरं महाविष्णुं ज्वलन्तं सर्वदोमुखं नृसिंहं भीषणं भद्रं ॐ उग्रं वीरं महाविष्णुं ज्वलन्तं सर्वदोमुखं नृसिंहं भीषणं भद्रं मृत्योर्मृत्युनमाम्यहम् ॐ उग्रं वीरं महाविष्णुं ज्वलन्तं सर्वदोमुखं नृसिंहं भीषणं भद्रं मृत्योर्मृत्युनमाम्यहम् उग्रं वीरं महाविष्णुं ज्वलन्तं सर्वदोमुखं नृसिंहं भीषणं भद्रं मृत्योर्मृत्युनमाम्यहम् ॐ उग्रं वीरं महाविष्णुं ज्वलन्तं सर्वदोमुखं नृसिंहं भीषणं भद्रं मृत्योर्मृत्युनमाम्यहम् ॐ उग्रं वीरं महाविष्णुं ज्वलन्तं सर्वदोमुखं नृसिंहं भीषणं भद्रं नमाम्यहम् ॐ उग्रं वीरं महाविष्णुं ज्वलन्तं सर्वदोमुखं नृसिंहं भीषणं भद्रं नमाम्यहम् उग्रं वीरं महाविष्णुं ज्वलन्तं सर्वदोमुखं नृसिंहं भीषणं भद्रं मृत्योर्मृत्युनमाम्यहम् ॐ उग्रं वीरं महाविष्णुं ज्वलन्तं सर्वदोमुखं नृसिंहं भीषणं भद्रं ॐ उग्रं वीरं महाविष्णुं ज्वलन्तं सर्वदोमुखं नृसिंहं भीषणं भद्रं नमाम्यहम् ॐ उग्रं वीरं महाविष्णुं ज्वलन्तं सर्वदोमुखं नृसिंहं भीषणं भद्रं नमाम्यहम् ॐ उग्रं वीरं महाविष्णुं ज्वलन्तं सर्वदोमुखं नृसिंहं भीषणं भद्रं नमाम्यहम् ॐ उग्रं वीरं महाविष्णुं ज्वलन्तं सर्वदोमुखं नृसिंहं भीषणं भद्रं नमाम्यहम् उग्रं वीरं महाविष्णुं ज्वलन्तं सर्वदोमुखं नृसिंहं भीषणं भद्रं नमाम्यहम् ॐ उग्रं वीरं महाविष्णुं ज्वलन्तं सर्वदोमुखं नृसिंहं भीषणं भद्रं नमाम्यहम् प्रत्त ॐ उग्रं वीरं महाविष्णुं ज्वलन्तं सर्वदोमुखं नृसिंहं भीषणं भद्रं नमाम्यहम् ॐ उग्रं वीरं महाविष्णुं ज्वलन्तं सर्वदोमुखं नृसिंहं भीषणं भद्रं नमाम्यहम् ॐ उग्रं वीरं महाविष्णुं ज्वलन्तं सर्वदोमुखं नृसिंहं भीषणं भद्रं नमाम्यहम् ॐ उग्रं वीरं महाविष्णुं ज्वलन्तं सर्वदोमुखं नृसिंहं भीषणं भद्रं ॐ उग्रं वीरं महाविष्णुं ज्वलन्तं सर्वदोमुखं नृसिंहं भीषणं भद्रं नमाम्यहम् ॐ उग्रं वीरं महाविष्णुं ज्वलन्तं सर्वदोमुखं नृसिंहं भीषणं भद्रं नमाम्यहम् ॐ उग्रं वीरं महाविष्णुं ज्वलन्तं सर्वदोमुखं नृसिंहं भीषणं भद्रं नमाम्यहम् ॐ उग्रं वीरं महाविष्णुं ज्वलन्तं सर्वदोमुखं नृसिंहं भीषणं भद्रं नमाम्यहम् ॐ उग्रं वीरं महाविष्णुं ज्वलन्तं सर्वदोमुखं नृसिंहं भीषणं भद्रं मृत्योर्मृत्युनमाम्यहम् ॐ उग्रं वीरं महाविष्णुं ज्वलन्तं सर्वदोमुखं नृसिंहं भीषणं भद्रं मृत्योर्मृत्युनमाम्यहम् ॐ उग्रं वीरं महाविष्णुं ज्वलन्तं सर्वदोमुखं नृसिंहं भीषणं भद्रं मृत्योर्मृत्युनमाम्यहम् ॐ उग्रं वीरं महाविष्णुं ज्वलन्तं सर्वदोमुखं नृसिंहं भीषणं भद्रं मृत्योर्मृत्युनमाम्यहम् ॐ उग्रं वीरं महाविष्णुं ज्वलन्तं सर्वदोमुखं नृसिंहं भीषणं भद्रं नमाम्यहम् ॐ उग्रं वीरं महाविष्णुं ज्वलन्तं सर्वदोमुखं नृसिंहं भीषणं भद्रं मृत्योर्मृत्युनमाम्यहम् ॐ उग्रं वीरं महाविष्णुं ज्वलन्तं सर्वदोमुखं नृसिंहं भीषणं भद्रं नमाम्यहम् ॐ उग्रं वीरं महाविष्णुं ज्वलन्तं सर्वदोमुखं नृसिंहं भीषणं भद्रं ॐ उग्रं वीरं महाविष्णुं ज्वलन्तं सर्वदोमुखं नृसिंहं भीषणं भद्रं नमाम्यहम् ॐ उग्रं वीरं महाविष्णुं ज्वलन्तं सर्वदोमुखं नृसिंहं भीषणं भद्रं मृत्योर्मृत्युनमाम्यहम् ॐ उग्रं वीरं महाविष्णुं ज्वलन्तं सर्वदोमुखं नृसिंहं भीषणं भद्रं नमाम्यहम् ॐ उग्रं वीरं महाविष्णुं ज्वलन्तं सर्वदोमुखं नृसिंहं भीषणं भद्रं नमाम्यहम् ॐ उग्रं वीरं महाविष्णुं ज्वलन्तं सर्वदोमुखं नृसिंहं भीषणं भद्रं मृत्योर्मृत्युनमाम्यहम् ॐ उग्रं वीरं महाविष्णुं ज्वलन्तं सर्वदोमुखं नृसिंहं भीषणं भद्रं मृत्योर्मृत्युनमाम्यहम् ॐ उग्रं वीरं महाविष्णुं ज्वलन्तं सर्वदोमुखं नृसिंहं भीषणं भद्रं नमाम्यहम् ॐ उग्रं वीरं महाविष्णुं ज्वलन्तं सर्वदोमुखं नृसिंहं भीषणं भद्रं मृत्योर्मृत्युनमाम्यहम् ओ उग्रं वीरं महाविष्णुं ज्वलन्तं सर्वदोमुखं नृसिंहं भीषणं भद्रं मृत्योर्मृत्युनमाम्यहम् ॐ उग्रं वीरं महाविष्णुं ज्वलन्तं सर्वदोमुखं नृसिंहं भीषणं भद्रं मृत्योर्मृत्युनमाम्यहम् ॐ उग्रं वीरं महाविष्णुं ज्वलन्तं सर्वदोमुखं नृसिंहं भीषणं भद्रं मृत्योर्मृत्युनमाम्यहम् ॐ उग्रं वीरं महाविष्णुं ज्वलन्तं सर्वदोमुखं नृसिंहं भीषणं भद्रं मृत्योर्मृत्युनमाम्यहम् ॐ उग्रं वीरं महाविष्णुं ज्वलन्तं सर्वदोमुखं नृसिंहं भीषणं भद्रं मृत्योर्मृत्युनमाम्यहम् ॐ उग्रं वीरं महाविष्णुं ज्वलन्तं सर्वदोमुखं नृसिंहं भीषणं भद्रं ॐ उग्रं वीरं महाविष्णुं ज्वलन्तं सर्वदोमुखं नृसिंहं भीषणं भद्रं नमाम्यहम् ॐ उग्रं वीरं महाविष्णुं ज्वलन्तं सर्वदोमुखं नृसिंहं भीषणं भद्रं नमाम्यहम् ॐ उग्रं वीरं महाविष्णुं ज्वलन्तं सर्वदोमुखं नृसिंहं भीषणं भद्रं मृत्योर्मृत्युनमाम्यहम् ॐ उग्रं वीरं महाविष्णुं ज्वलन्तं सर्वदोमुखं नृसिंहं भीषणं भद्रं ॐ उग्रं वीरं महाविष्णुं ज्वलन्तं सर्वदोमुखं नृसिंहं भीषणं भद्रं नमाम्यहम् ॐ उग्रं वीरं महाविष्णुं ज्वलन्तं सर्वदोमुखं नृसिंहं भीषणं भद्रं ॐ उग्रं वीरं महाविष्णुं ज्वलन्तं सर्वदोमुखं नृसिंहं भीषणं भद्रं नमाम्यहम् ॐ उग्रं वीरं महाविष्णुं ज्वलन्तं सर्वदोमुखं नृसिंहं भीषणं भद्रं ॐ उग्रं वीरं महाविष्णुं ज्वलन्तं सर्वदोमुखं नृसिंहं भीषणं भद्रं मृत्योर्मृत्युनमाम्यहम् ॐ उग्रं वीरं महाविष्णुं ज्वलन्तं सर्वदोमुखं नृसिंहं भीषणं भद्रं मृत्योर्मृत्युनमाम्यहम् उग्रं वीरं महाविष्णुं ज्वलन्तं सर्वदोमुखं नृसिंहं भीषणं भद्रं नमाम्यहम् ॐ उग्रं वीरं महाविष्णुं ज्वलन्तं सर्वदोमुखं नृसिंहं भीषणं भद्रं नमाम्यहम्